स्थान ऊर्जे दधातना यो वः शिवतमोरसस्तस्य भाजयते हनः तस्मारङ्गमामभोजस्य क्षया जजिन्वथा हिरण्यवर्णाश्रुतयः पावकायासु जातः कश्यपोया सुन्द्रः या सागं राजा वर्णो याति मध्ये सत्यानृते अपपश्यञ्जनानाम् यासान् देवादिविशृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यन्त्यो न भवन्तु शिवेन मा चक्षुषा पश्यतामः शिवया तनुभो वस्पृशतत्वचं मे भग्नेगुं रक्षुषतो वे भोमयवर्चो फलमोचो निदत्ता पवमानः सुवर्चनः वितर्षणिः यः पोता स पुनातु मादेव जना पुनन्तु मनवोऽधिजा विश्व आयवः जातवेदः पवित्रवत् शुक्रेण देवदीप्यते यत्ते पवित्रमर्चिषि ब्रह्मतेन पुनीमहे पवित्रेण सवेन च वैश्वदेवी पुनते देव्यागात् तजामुदन्तः सधमात्येषु वैश्वानरो रश्मिभिर्मा पुनातो या वा पृथिवी पयसा पयोभिः बृहद्भिः सवितस्त्रुभिः अग्ने दक्षैः पुनाहिमा येनापो दिव्यङ्कषः इदं ब्रह्म पुनीमहे ऋषिभिः संहृतं रसम् अजितं मातरिश्वना ऋषिभिः संहृतं रसम् सरस्वती दुहे क्षीरकं सर्पिर्मधोदकम् सुदुहाहि घृतश्च्युतः ऋषिभिः संहृतो रसः पावमानेर्दिशन्तु नः कामान् समर्थयन्तु नः